सुप्रभातम्। तर्कभाषा कक्षां प्रति सर्वेषां हार्दं स्वागतम्। आदौ मङ्गलश्लोकं वदामः। बालोऽपि योऽन्यायेन ये प्रवेशम् अल्पेन वाञ्छत्यरसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेष। तेजसः निरूपणम् अस्माभिः कृतं पूर्वतनकक्षायां। तदनन्तरं वायुनिरूपणम् अत्र क्रियते। वायुत्व अभिसम्बन्धत्वान् वायुः प्रदोषः अस्ति। त्वगिन्द्रिय शरीर वात प्राणादिभेद भिन्नः स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व वेगवान् स च स्पर्शानुमेयः। तत्रापि मुद्रणदोषः अस्ति। तथा हि योऽयं वायो वाति अनुष्णाशीतस्पर्शः उपलभ्यते स गुणत्वात् गुणिनमन्तरेण अनुपपद्यमानः गुणिनम् उपयाति। गुणी च वायुरेव पृथिव्याद्यनुपलब्धेः पृथिवी वायु व्यतिरेकेण अनुष्णाशीतस्पर्शाभावात् स च द्विविधः नित्यानित्यभेदात् नित्यः परमाणुरूपः अनित्यः कार्यरूपः इति वायु निरूपयति। वायुः कः इति तस्य लक्षणं वदति। वायुत्व अभिसम्बन्धवान् वायुः। वायुत्वं यत्र अस्ति सः एव वायुः इति तस्य लक्षणं तैः उच्यते। कुत्र अस्ति सः वायुः, कुत्र कुत्र कीदृशः वायुः इत्युक्ते त्वगिन्द्रिय शरीर वात प्राणादिभेदभिन्नः इति एतावत्सु स्थलेषु वायुः अस्ति इति ते वदन्ति। त्वगिन्द्रियम् अस्माकं यत् चर्म अस्ति यत् त्वगिन्द्रियं शरीरं, शरीरस्य अन्तः अपि वायुः अस्ति। वातः यः प्रसिद्धः वायुः अस्ति सः। प्राणादिभेदभिन्नः, प्राण अपान इति पञ्चप्रभेदाः सन्ति, तद्युक्तः एषः सर्वोऽपि वायुरेव इति नैयायिकाः कथयन्ति। के गुणाः सन्ति वायौ इत्युक्ते तान् गुणान् एकत्रीकरोति ग्रन्थकारः। स्पर्शः, संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, परत्वम्, अपरत्वं, वेगः इति एतावन्तः गुणाः वायोः सन्ति। कथं ज्ञायते वायुः अस्ति इति? अत्र सः कथयति स च स्पर्शानुमेयः। स्पर्शेण वयम् अनुमातुं शक्नुमः वायुः अस्ति इति। स च स्पर्शानुमेयः। तथा हि कथं किं तत्रत्यम् अनुमानम् इत्युक्ते सः वदति योऽयं वायो वाति अनुष्णाशीतस्पर्शः उपलभ्यते स गुणत्वात् गुणिनमन्तरेण अनुपपद्यमानः गुणिनम् अनुमापयति। योऽयं वायो वाति, यदा वायुः वाति यः अनुष्णाशीतस्पर्शः उपलभ्यते। यदा वायुः वाति, सामान्यवायुः यदा वाति, यदा बहिः वयं गत्वा तिष्ठामः कुत्रचित् समुद्रतीरे वा अथवा सामान्यप्रदेशेषु वायुः वाति इति यदा यः अनुभवः भवति तस्मिन् समये यः अनुष्णाशीतस्पर्शः उपलभ्यते। अस्माकं शरीरे, अस्माकं चर्मणि कीदृशः स्पर्शः अस्माभिः ज्ञायते? अनुष्णाशीतः। उष्णः अपि न, अशीतः, शीतलः अपि न, तादृशः मध्यमः कश्चन स्पर्शः उपलभ्यते। स च गुणत्वात्, स्पर्शः इति कश्चन गुणः, रूपरसगन्धस्पर्श इति सः अपि गुणेषु अन्तर्भूतः। सः गुणः गुणत्वात् गुणिनमन्तरेण, सः गुणः इत्यतः गुणी कश्चित् भवेदेव तादृशस्य स्पर्शगुणस्य। गुणी च वायुरेव। कः सत्र गुणी इत्युक्ते वायुः एव गुणी। पृथिव्याद्यनुपलब्धेः, तस्य स्पर्शस्य आश्रयः पृथिवी इति वक्तुं न शक्यते। अनुपलब्धेः, पृथिवी तत्र कापि नास्ति। पृथिवी वायु व्यतिरेकेण अनुष्णाशीतस्पर्शाभावात्, पृथिवी वायुं विना अनुष्णाशीतस्पर्शः कुत्रापि नास्ति। अतः
गुणः यः अस्ति स्पर्शः तस्य आश्रयः वायुः एव, अन्यः कोऽपि नास्ति। स च द्विविधः नित्य अनित्यभेदात्। पूर्वं यथा उक्तं तेजः इत्यादि पृथिवी विषये तेजसा विषये सर्वत्रापि यथा उक्तमस्ति, स च द्विविधः नित्यः अनित्यश्च। नित्यः परमाणुरूपः, नित्यः वायुः परमाणुरूपः, अनित्यः कार्यरूपः इति द्वैविध्यम् अत्रापि अस्ति इति वायुनिरूपणं कृत्वा इदानीं कार्यस्य उत्पत्तिक्रमः इति अत्र निरूप्यते। पङ्क्तिं पठामि। कार्यस्य उत्पत्तिक्रमः तत्र पृथिव्यादीनां चतुर्णाम् उत्पत्तिविनाशक्रमः कथ्यते। द्वयोः परमाणोः क्रियया संयोगे सति द्व्यणुकमुत्पद्यते। तस्य परमाणु समवायिकारणम्, तत्संयोगः असमवायिकारणम्, अदृष्टादि निमित्तकारणम्। तत्र त्रयाणां द्व्यणुकानां क्रियया संयोगे सति त्रिणुकमुत्पद्यते। तस्य द्व्यणुकानि समवायिकारणम्, शेषं पूर्ववत्। एवं त्रिणुकैः चतुरणुकैश्च अपरं स्थूलतरम्, तैः अपरं स्थूलतमम्। एवं क्रमेण महती पृथिवी, महत्यः आपः, महत्तेजः, महान् वायुः च उत्पद्यते। कार्यगतरूपादयः स्वाश्रयकारणगतेभ्यः रूपादिभ्यः जायन्ते। कारणगुणा हि कार्यगुणान् आरभन्ते इति न्यायात् इति कार्यस्य उत्पत्तिक्रमं सः अत्र दर्शयति। कार्यं यत् कार्यम् इति वयं वदामः तत् कथम् उत्पद्यते इति अत्र निरूप्यते। कार्यस्य उत्पत्तिक्रमः तत्र पृथिव्यादीनां चतुर्णाम् उत्पत्तिविनाशक्रमः कथ्यते। पृथिवी, अप, तेजः, वायुः इति एते चत्वारः ये सन्ति, तेषाम् उत्पत्तिविनाशक्रमः अत्र कथ्यते। कथं भवति तेषाम् उत्पत्तिः वा विनाशः वा कथं भवति इति अत्र निरूपयति। द्वयोः परमाणोः क्रियया संयोगे सति द्व्यणुकम् उत्पद्यते। तस्य परमाणु समवायिकारणम्। अत्र न्यायमते कथं कार्यम् उत्पद्यते इति अत्र निरूपयति सः। परमाणुद्वयं भवति। परमाणुद्वयं द्वयोः परमाणोः यदा क्रिया भवति तया क्रियया संयोगः भवति। संयोगः यदा भवति द्वयोः परमाणोः द्व्यणुकम् इति उत्पद्यते। द्वि अणुकं तत्र नाम्नि एव अस्ति, अणुद्वयं भवति इत्यर्थः। किन्तु तत् अणुद्वयं पृथक् नास्ति, तत्र मिलित्वा तस्य नाम द्व्यणुकम् इति उच्यते। नैयायिकानां मते तत् द्व्यणुकम्, अणुद्वयमस्ति इत्यतः तत्र तस्य नाम द्व्यणुकम् इति। द्वयोः परमाणोः क्रियया संयोगे सति द्व्यणुकम् उत्पद्यते। यथा अस्माभिः पूर्वमपि पठितमस्ति, घटस्य कपालः समवायिकारणम्, कपालद्वयसंयोगः असमवायिकारणम्। अत्रापि द्व्यणुकस्य परमाणुः समवायिकारणम्। तदेव सः वदति, तस्य परमाणु समवायिकारणम्। तत्संयोगः परमाणुद्वयसंयोगः असमवायिकारणम्। तर्हि निमित्तकारणं किम्? अदृष्टम् इत्यादिकम्। इत्येवं क्रमेण द्व्यणुकम् उत्पद्यते। अतः प्रथमं परमाणुद्वयम् आसीत्, परमाणुद्वयस्य संयोगः जातः, द्व्यणुकम् उत्पन्नम्। तादृशानि त्रीणि द्व्यणुकानि तादृशानां त्रयाणां द्व्यणुकानां यदा संयोगः भवति तदा त्र्यणुकम् उत्पद्यते। आदौ एकः परमाणुः, तादृशं परमाणुद्वयं,
यदा तादृशपरमाणुद्वयसंयोगः भवति द्व्यणुकम् उत्पद्यते। अतः द्वितीयस्तरे किमस्ति? द्व्यणुकमस्ति। तृतीयस्तरे तादृशानां द्व्यणुकानां त्रयम्, नाम कति परमाणवः जाताः? 6 परमाणवः जाताः। तस्य नाम त्र्यणुकम् इति, त्रिअणु इति अर्थः। त्रिअणु इति यद्यपि नाम अस्ति, किन्तु एकैकस्मिन् अपि तत्र अणुद्वयम् अस्ति, आहत्य 6 परमाणवः भवन्ति। तत्र त्रयाणां द्व्यणुकानां, त्रीणि द्व्यणुकानि, त्रयाणां द्व्यणुकानां क्रियया संयोगे सति त्र्यणुकम् उत्पद्यते। तस्य द्व्यणुकानि, एतादृशस्य त्रिणुकस्य किं समवायिकारणं? द्व्यणुकानि समवायिकारणं। शेषं पूर्ववत् इत्युक्ते असमवायिकारणं द्व्यणुकसंयोगः, निमित्तकारणम् अदृष्टम् इति। तथैव अग्रे एवं त्रिणुकैः चतुर्णकम्, एवं पुनः संयोगः यदा भवति चतुर्णकम् उत्पद्यते। चतुर्णकैश्च अपरं स्थूलतरम् इति एवम् अग्रे स्थूलतरं द्रव्यम् उत्पद्यते। तैरपरं स्थूलतमम्, स्थूलम् इत्यस्य तत्र उद्भूतरूपयुक्तम् इत्यर्थः। एवं क्रमेण महती पृथिवी, महत्यः आपः, महत्तेजः, महान् वायुश्च उत्पद्यते। कार्यगतरूपादयः, तर्हि इदानीं पृथिव्यां वा अन्यत्र वा यद् रूपमस्ति, वर्णः अस्ति, तत् कथं जायते इत्युक्ते स्वाश्रयकारणगतेभ्यः रूपादिभ्यः जायन्ते। घटः जातः, घटस्य रूपस्य किं कारणम् इत्युक्ते कपालस्य रूपं। स्व आश्रय कारणं यदस्ति तद्गतं यद् रूपमस्ति तेन कार्यगतं रूपं जायते। कथम् अस्माभिः ज्ञायते इत्युक्ते तत्र न्यायः कश्चन अस्ति, कारणगुणा हि कार्यगुणान् आरभन्ते इति न्यायात्। कारणगुणाः ये सन्ति, कारणे विद्यमानाः गुणाः ते कार्यगुणान् जनयन्ति इति न्यायः कश्चन अस्ति। अतः कार्यगतरूपादयः कथं जायन्ते? स्वाश्रयकारणगतेभ्यः रूपादिभ्यः जायन्ते। रूपादिभ्यः इति अन्ये गुणाः अपि एवमेव। अतः नैयायिकानां इयं प्रक्रिया। परमाणुः एकः इति प्रथमस्तरः, द्वयोः परमाणोः संयोगे सति द्व्यणुकम् उत्पद्यते। त्रयाणां द्व्यणुकानां संयोगे सति त्र्यणुकम् उत्पद्यते। त्र्यणुकमेव त्रसरेणुः इत्यपि वदन्ति न्यायशास्त्रे इति। एषा मुख्या प्रक्रिया। तदनन्तरम् अग्रे स्वयं प्रवर्तते। महत् द्रव्यं दृश्यते उद्भूतरूपयुक्तम्। अत्र कश्चन श्लोकः अस्ति, प्रायः अग्रिमे पुटे दत्तः अस्ति इति भाति। अग्रे इतोपि अस्ति परमाणुनिरूपणम् इत्यादिकं सर्वमपि। अहं किञ्चित् अत्र श्लोकं दर्शयामि। जालसूर्यमरीचिस्थं यत् सूक्ष्मं दृश्यते रजः तस्य षष्ठतमो भागः परमाणुर्निगद्यते इति। एतत् चित्रं दृश्यते इति चिन्तयामि। अस्मिन् चित्रे एतत् प्रसिद्धमस्ति। सामान्यतः इदानीं नगरेषु एतादृशं वातावरणं कदाचित् न स्यात्, किन्तु एतादृशं तु दृश्यं वयं सर्वे दृष्टवन्तः एव स्मः। अत्र प्रातः काले यदा सूर्यकिरणाः आगच्छन्ति अन्तः, लघु लघु धूलिकणाः अस्माभिः सामान्यतः अवलोकयितुं शक्यन्ते। तदेव सः अत्र श्लोके वदति, जालसूर्यमरीचिस्थं यत् सूक्ष्मं दृश्यते रजः तस्य षष्ठतमो भागः परमाणुः स उच्यते इति। जालसूर्यमरीचिस्थं, यदा वातायने यः जालः अस्ति, वातायनात् अन्तः आगच्छन् सूर्यः, सूर्यमरीचिः सूर्यकिरणः, सूर्यकिरणस्थं यत् सूक्ष्मं रजः दृश्यते, सूक्ष्मा या धूलिः दृश्यते, तादृशधूलिकणस्य यः षष्ठतमो भागः,
1/6 इति वदन्ति, षष्ठतमो भागः यः अस्ति सः परमाणु निगद्यते, सः एव परमाणुः इति नैयायिकानां मतम्। अत्र सारल्यं भवतु इति प्राचीनश्लोकः, तस्य चित्रमपि दर्शितम्। इदानीं कार्यस्य उत्पत्तिक्रमः उक्तः, तस्य उत्पन्नस्य विनाशः अपि कथं भवति इति कथयति। उत्पन्नस्य विनाशः इति निरूपयति। एवम् उत्पन्नस्य रूपादिमतः कार्यद्रव्यस्य घटादेरवयवेषु कपालादिषु नोदनाद् अभिघाताद्वा क्रिया जायते, तया विभागः। तेन अवयवारम्भकस्य असमवायिकारणभूतस्य संयोगस्य नाशः क्रियते। ततः कार्यद्रव्यस्य अवयविनः नाशः, घटादेर्नाशः। एतेन समवायिकारणनाशे द्रव्यनाशः दर्शितः। क्वचित् समवायिकारणनाशे द्रव्यनाशः, यथा पूर्वोक्तस्यैव पृथिव्यादेः संहारे सञ्जिहीर्षोः महेश्वरस्य सञ्जिहीर्षा जायते। ततः द्युणुकारम्भकेषु परमाणुषु क्रिया, तया विभागः। ततस्तयोः संयोगनाशे सति द्युणुकेषु नष्टेषु स्वाश्रयनाशात् त्रिणुकादिनाशः। एवं क्रमेण पृथिव्यादिनाशः, यथा वा तन्तूनां नाशेन पटनाशः, तद्गतरूपादीनां स्वाश्रयनाशेनैव नाशः। अन्यत्र तु सत्येव आश्रये विरोधिगुणप्रादुर्भावेन विनाशः, यथा पाकेन घटादेः रूपनाशः इति। अत्र उत्पन्नस्य विनाशं सः दर्शयति। कथं भवति उत्पन्नस्य विनाशः इति। एवम् उत्पन्नस्य रूपादिमतः कार्यद्रव्यस्य, एवं यदुत्पन्नं रूपादिमत कार्यद्रव्यं तस्य कथं विनाशः भवति इति अत्र दर्शयति। एवमुत्पन्नस्य रूपादिमतः कार्यद्रव्यस्य, रूपादियुक्तस्य कार्यद्रव्यस्य यत् कार्यम् अस्ति, कार्यरूपं यद् द्रव्यम् अस्ति, तस्य घटादेरवयवेषु अवयवेषु कपालादिषु नोदनात् अभिघाताद्वा, नोदनं भवति अथवा अभिघातः भवति, तेन क्रिया जायते, तया विभागः। तेन अवयवारम्भकस्य असमवायिकारणभूतस्य संयोगस्य नाशः क्रियते। वयं जानीमः एव, इदानीं घटः यः अस्ति, घटः कपालद्वयसंयोगेन जातः। कपालद्वयसंयोगः यदि घटनाशः इति वक्तव्यं, तत्र किं भवेत्? तादृशकपालद्वयसंयोगस्य नाशः भवेत्। तदेव अत्र कथयति सः। कार्यद्रव्यस्य रूपादिमतः, रूपादियुक्तस्य घटादेरवयवेषु कपालादिषु, घटादि अवयवाः ये सन्ति कपालादयः, तत्र नोदनं वा अभिघातो वा, अभिघातः इत्यस्य ताडनम् इत्यर्थः, अभिघाताद्वा क्रिया जायते। क्रिया यदा भवति तया विभागः जायते, विभागः भवति नाम भेदनं भवति। अतः यदा विभागः भवति तेन अवयवारम्भकस्य असमवायिकारणभूतस्य संयोगः खलु कारणं, कपालद्वयसंयोगः घटं प्रति कारणम्। अतः असमवायिकारणं यदस्ति कपालद्वयसंयोगः, तस्य नाशः क्रियते। कपालद्वयसंयोगः नष्टः, संयोगः नष्टः इत्यस्य कः अर्थः? कार्यद्रव्यस्य अवयविनः घटादेर्नाशः। अवयवी यः अस्ति घटः, तस्य नाशः भवति, तत् कार्यद्रव्यम्। एतेन असमवायिकारणनाशे द्रव्यनाशो दर्शितः। अतः घटादेः नाशः इत्यस्य कः अर्थः? असमवायिकारणं यदा नष्टं भवति
कपालद्वयोः संयोगः यदा नष्टः भवति तदा द्रव्यनाशः घटनाशः दर्शितः। अथवा कुत्रचित् समवायिकारणनाशे द्रव्यनाशः अपि दर्श्यते। यथा क्वचित् समवायिकारणनाशे द्रव्यनाशः दर्शितः, कपालस्यैव नाशः इति तादृशमपि दर्शयति। कथं भवति तादृशं? यथा पूर्वोक्तस्यैव पृथिव्याधेः, पूर्वतन उदाहरणमेव यदि स्वीकुर्मः, पूर्वोक्तस्यैव पृथिव्याधेः संहारे पृथिवी संहारः करणीयः इति सञ्जिहीर्षोः महेश्वरस्य सञ्जिहीर्षा जायते। महेश्वरः चिन्तयति पृथिव्याः नाशः करणीयः इति, तस्य सञ्जिहीर्षा संहार इच्छा भवति। ततः णुकारम्भकेषु परमाणुषु क्रिया, तया विभागः। अतः सः ईश्वरः किं करोति? परमाणुषु क्रियां करोति, क्रिया नाम विभागक्रियां करोति। कुत्र? द्विणुक आरम्भकेषु। द्विणुकस्य मूलं किं? मूलकारणं परमाणुः, तत्र क्रियां जनयति सः ईश्वरः, तया विभागः। क्रिया क्रियातो विभागः इति प्रसिद्धम्। विभागः यदा भवति किं भवति? तयोः संयोगनाशः भवति, द्विणुकयोः संयोगनाशः भवति। संयोगनाशः यदा भवति त्रिणुकमपि नश्यति। एवम् अग्रेपि पृथिव्यादिनाशः भवति। अथवा तन्तूनां नाशेन पटनाशः, एतदपि अत्यन्तं प्रसिद्धं। तन्तवः एव पृथक् क्रियन्ते, नाशः क्रियते, पटः अपि तेन नश्यति। तद्गतरूपादीनां, पटगतरूपादीनां कथं नाशः? स्वाश्रयनाशेनैव नाशः, तन्तुरूपस्य अथवा तन्तोः नाशेनैव नाशः भवति। अन्यत्र तु सत्येव आश्रये विरोधिगुणप्रादुर्भावेन विनाशः, यथा पाकेन घटादेः रूपनाशः। अन्यत्र तु अन्येषु उदाहरणेषु विरोधिगुणः यदा उत्पद्यते तदा एव तस्य विनाशः भवति। यथा पाकेन घटादेः रूपनाशः। पाकेन, घटस्य विषये अत्र उदाहरणं स्वीकुर्वन्ति। घटस्य एकं रूपं भवति, यदि अन्यद्रूपं बहु तस्य उष्णीकरणं कुर्मः तस्य रूपमेव अन्यत् भवति। अतः यदा पाकः भवति घटादेः रूपनाशः भवति। अथवा यदि आम्रफलं वयं आम्रस्य उदाहरणं यदि स्वीकुर्मः, तत्र यदा पाकः भवति तदा पाकेन पूर्वरूपं नश्यति, हरितरूपं नश्यति, पीतरूपम् उत्पद्यते। एवं रूपनाशः अपि तत्र भवति। इत्येवं सः उत्पन्नस्य विनाशः कथं भवति इति एतावता निरूपितवान्। अत्र इदानीं पृच्छति सः, भवद्भिरुक्तम् एतावत्पर्यन्तम् उपन्यासः कृतः। कः उपन्यासः कृतः? परमाणुः भवति, परमाणुद्वय संयोगेन द्विणुकम् उत्पद्यते इति भवद्भिः उपन्यासः कृतः। अत्र ते पृच्छन्ति, भोः भवद्भिरुक्तं परमाणुः अस्ति, परमाणुद्वय संयोगेन द्विणुकम् उत्पद्यते, अनन्तरं त्रिणुकम् इति क्रमः सर्वोऽपि उक्तः, तत्सर्वं समीचीनं, किन्तु परमाणु सद्भावे किं प्रमाणम् इति सः पृच्छति। किं पुनः परमाणु सद्भावे प्रमाणम् उच्यते? यदिदं जालसूर्यमरीचिस्तं सर्वतः सूक्ष्मतमं रजः उपलभ्यते तत् स्वल्पपरिमाणद्रव्य आरब्धं कार्यद्रव्यत्वात् घटवत्, तच्च द्रव्यं कार्यमेव महद्द्रव्य आरम्भकस्य कार्यत्वनियमात्, तदेवं द्विणुकाख्यं द्रव्यं सिद्धम्। तदपि स्वल्पपरिमाण समवायिकारण आरब्धं कार्यद्रव्यत्वात् घटवत्, यस्तु द्विणुकारम्भकः स एव परमाणुः स च अनारब्ध एव इति। ननु कार्यद्रव्यारम्भकस्य कार्यद्रव्यत्व अव्यभिचारात् तस्य कथम् अनारब्धत्वम् उच्यते? अनन्तकार्यपरम्परा दोषप्रसङ्गात्। तथा च सति अनन्तद्रव्यारब्धत्व अविशेषेण मेरुसर्षपयोरपि तुल्यपरिमाणत्व प्रसङ्गः, तस्मात् अनारब्ध एव परमाणुः इति सः अत्र परमाणुनिरूपणं करोति। तत्र पूर्वपक्षी पृच्छति, किं भोः भवद्भिरुक्तम् एतावत्कालपर्यन्तं कथा उक्ता, परमाणुः अस्ति, द्विणुकमस्ति इति सर्वं कथा उक्ता भवता, तत्सर्वं समीचीनमेव,
किन्तु परमाणुः अस्ति इत्यत्र किं प्रमाणं? भवन्तः एवमेव कथां वदन्ति, परमाणु वस्तुतः परमाणुः इति अस्ति वा, किं तत्र प्रमाणम् इति सः आक्षेपति। तदा नैयायिकः वदति, उच्यते सत्यं वयं परमाणुम् अङ्गीकुर्मः, कथम् अस्माकं किं प्रमाणमस्ति? यदिदं जालसूर्यमरीचिस्थं, यदा वातायने प्रातःकाले सूर्य आतपः अस्माभिः दृश्यते, जालसूर्यमरीचिस्थं सर्वतः सूक्ष्मतमं, तेषु अपि अत्यन्तं सूक्ष्मतमं यद् रजः धूलिः उपलभ्यते तत् स्वल्पपरिमाणाद्रव्यारब्धं कार्यद्रव्यत्वात् घटवत् इति अस्माकम् अनुमानम्। यद् रजः तत् स्वल्पपरिमाणद्रव्यारब्धं, तत् सा धूलिः किञ्चित् परिमाणद्रव्यारब्धं, तस्य किमपि कारणं स्यादेव, कार्यद्रव्यत्वात् घटवत्। तत् कार्यद्रव्यम् अस्ति, नाम तद् द्रव्यमपि अस्ति, कार्यरूपमपि अस्ति। यथा घटः अस्ति, तस्य कश्चन कपालः इति कारणं किञ्चन अस्ति तस्य, तद्वदेव अस्यापि धूलेः किमपि कारणं स्यादेव। तच्च द्रव्यं कार्यमेव, तच्च द्रव्यं, तस्य यत् कारणभूतं द्रव्यमस्ति तद् द्रव्यं कार्यमेव, महद्द्रव्यारम्भकस्य कार्यत्वनियमात्। यत्किमपि महद्द्रव्यम् अस्ति, नाम उद्भूततया यद्रूपं दृश्यते तादृशं महद्द्रव्यं यदस्ति, तादृशद्रव्य आरम्भकस्य कार्यत्वनियमात्, तस्य द्रव्यारम्भकं यद्भवति तस्य कार्यत्वनियमात्, तत् कार्यम् उत्पादयति इत्येव नियमः। इति एवं क्रमेण तदेवं द्व्यणुकाख्यं द्रव्यं सिद्धम्। तस्य इदानीं तर्हि तादृशस्य त्र्यणुकस्य, नाम यद् रजः त्र्यणुकम् इति यदुक्तं, जालसूर्यमरीचिस्थं यस्सूक्ष्मं दृश्यते रजः इति यदुक्तं, तत् त्र्यणुकम् इति यदुक्तं, तस्य षष्ठतमो भागः इति। षष्ठतमो भागः इत्यस्य कः अर्थः? एतद् रजः यदस्ति तत् त्र्यणुकम् इति अस्माभिः ज्ञायते। तादृशस्य त्र्यणुकस्य द्व्यणुकाख्यं द्रव्यं सिद्धं, कार्यरूपम्। तस्य त्र्यणुकस्य कारणं किमस्ति? द्व्यणुकं कारणमिति द्व्यणुकाख्यं द्रव्यं सिद्धम्। तादृशं यद् द्व्यणुकमस्ति तद् द्व्यणुकमपि स्वल्पपरिमाण समवायिकारणार्थं, तद् द्व्यणुकमपि तस्यापि किमपि समवायिकारणम् अवश्यं स्यादेव। स्वल्पपरिमाण समवायिकारण आरब्धं यद् द्व्यणुकम् इति भवद्भिरुक्तं तदपि किञ्चित् समवायिकारण आरब्धं भवेदेव। कथं? पूर्वोक्त अनुमानेनैव, कार्यद्रव्यत्वात् घटवत्। कार्यद्रव्यम् अस्ति द्व्यणुकं, यथा घटः, घटस्य किमपि समवायिकारणमस्ति, तथा एतस्यापि समवायिकारणं भवेदेव। स च परमाणुः। यस्तु द्व्यणुकारम्भकः स एव परमाणुः। यः द्व्यणुकं प्रति कारणमस्ति स एव परमाणुः। स च अनारब्धः एव, परमाणोः किमपि कारणं नास्ति इति नैयायिकानां मतं। परमाणुः एव अन्तिमः, तस्मात् परमाणोरपि किमपि अन्यत् कारणम् इति नास्ति। स च अनारब्ध एव, परमाणुः अनारब्धः, नित्यः एव। तत्र पुनः ते आक्षेपं कुर्वन्ति, ननु कार्यद्रव्यारम्भकस्य कार्यद्रव्यत्व अव्यभिचारात् तस्य कथम् अनारब्धत्वम् उच्यते? अनन्तकार्यपरम्परादोषप्रसङ्गात्। तत्र नैयायिकानां काचित् समस्या भवति। यदि परमाणोः अपि किमपि कारणमस्ति इति स्वीक्रियते, तत्र सः आक्षेपं करोति, ननु कार्यद्रव्य कार्यद्रव्यत्व अव्यभिचारात् तस्य कथम् अनारब्धत्वम्? यथा पूर्वोक्त उदाहरणेषु कार्यद्रव्यं यद्भवति तस्य आरम्भकं, तस्य यत् कारणं भवति, तस्य तादृशस्य कारणस्य कार्यद्रव्यत्व अव्यभिचारात्, तत् कार्यद्रव्यमपि इत्यतः, तदपि कार्यद्रव्यम् इत्यतः तस्य कथम् अनारब्धत्वं? तत् कथं भवन्तः नित्यः अनारब्धः इति कथयन्ति? उच्यते अनन्तकार्यपरम्परा दोषप्रसङ्गात्।
यदि परमाणोरपि किमपि कारणमस्ति इति स्वीकुर्मः तस्य पुनः कारणमिति अनन्तकार्यपरम्परादोषः तत्र भवति। तथा च सति अस्तु तथा दोषः भवतु इत्युक्ते तदा ते वदन्ति तथा सति अनन्तद्रव्य आरब्धत्व विशेषेण अनन्तद्रव्याणि आरब्धानि इति यदि वयं स्वीकुर्मः एकस्य कार्यम् इति यदि वयं स्वीकुर्मः मेरुसर्षपयोरपि तुल्यपरिमाणत्वप्रसङ्गः। मेरुपर्वतः अस्ति, महान् मेरुपर्वतः, सर्षपोऽपि अस्ति, लघुसर्षपः अस्ति, तेषामपि तुल्यपरिमाणत्वप्रसङ्गः। सर्षपः मेरुश्च समानः इति स्यात् इति तादृशः दोषः उत्पद्यते। तस्मात् अनारब्धः एव परमाणुः, अतः परमाणुः नित्यः अनारब्धः एव इति नैयायिकानां मतम्। त्रिणुकस्य महत्त्वम् इति अग्रिमं विषयं स्वीकरोति। त्रिणुकस्य महत्त्वम् इति स्वीकरोति। पङ्क्तिं पठामि। द्व्यणुकं तु द्वाभ्यामेव परमाणुभ्याम् आरभ्यते एकस्य अनारम्भकत्वात् त्र्यादिकल्पनायां प्रमाणाभावात्। त्रिणुकं तु त्रिभिरेव द्व्यणुकाभ्याम् आरभ्यते एकस्य अनारम्भकत्वात्। द्वाभ्याम् आरम्भे कार्यगुणमहत्व अनुपपत्तिप्रसङ्गात्। कार्यैः महत्त्वं कारणमहत्वाद्वा कारणबहुत्वाद्वा। तत्र प्रथमस्य असम्भवात् चरमम् एषितव्यम्, न च चतुरादिकल्पनायां प्रमाणमस्ति। त्रिभिरेव महत्वारम्भ उपपत्तेः इति। तत्र सः पृच्छति, भवद्भिः कथा उक्ता अत्र त्रिणुकम् एव महत्त्वं, त्रिणुके एव महत्त्वमस्ति, तत् कथम् इति सः पृच्छति। भवतां किं मतं? त्रिणुकमिति यदस्ति तदेव दृश्यते, जालसौर्यमरीचिस्तमिति सर्वं तस्मिन्नेव महत्त्वमस्ति, उद्भूतरूपमस्ति, अतः तस्यैव महत्त्वम् इति भवन्तः कथं वदन्ति? द्व्यणुके महत्त्वं नास्ति वा इति तस्य प्रश्नः। तदा सः उत्तरं ददाति। द्व्यणुकं तु द्वाभ्यामेव परमाणुभ्याम् आरभ्यते एकस्य अनारम्भकत्वात्। द्व्यणुकं कथम् उत्पन्नमिति अस्माभिर्वक्तव्यं? द्वाभ्यां परमाणुभ्याम् इति वक्तव्यं। परमाणुभ्याम् आरभ्यते एकस्य अनारम्भकत्वम्। एकं चेत् तत् कारणं न भवति, द्वयं भवेदेव कार्य उत्पत्त्यर्थं। त्र्यादिकल्पनायां प्रमाणाभावात्। अस्तु तर्हि त्रयः परमाणवः इति स्वीकुर्मः इत्युक्ते तस्य तादृशं प्रमाणं नास्ति, परमाणुद्वयम् इत्येव स्वीकरणीयम्। त्रिणुकं तु त्रिभिरेव द्व्यणुकाभ्याम् आरभ्यते। त्रिणुकमपि तथैव। त्रिणुकं त्रिभिः द्व्यणुकैः आरभ्यते एकस्य अनारम्भकत्वात्। अस्तु तर्हि भवतामेव न्यायः अस्ति, द्वयं भवेत् इति। इदानीं त्रिणुकं किमुक्तं? भवतां मते त्रिणुकं किमुक्तं? त्रीणि द्व्यणुकानि इति भवतां मतमस्ति। तथा मास्तु, एकं द्व्यणुकं स्वीकुर्मः इत्युक्ते भवतां न्यायः पुनरपि अस्ति एकस्य अनारम्भकत्वात्। एकं चेत् आरम्भं कर्तुं न शक्नोति अन्यस्य, तर्हि द्वयमिति स्वीकुर्मः। भवतां मते किमस्तं? त्रीणि द्व्यणुकानि इति किमर्थं वदन्ति? त्रिभिः द्व्यणुकैः इति। द्व्यणुकद्वयमिति स्वीकुर्मः इति सः आक्षेपति। तदा सः उत्तरं वदति, द्वाभ्याम् आरम्भे कार्यगुणमहत्व अनुपपत्तिप्रसङ्गात्। अत्र परमाणुः न दृश्यते, तथैव द्व्यणुकमपि न दृश्यते, किन्तु त्रिणुकं दृश्यते। त्रिणुकं किमर्थं दृश्यते? तत्र त्रिणुके महत्त्वमस्ति, महत्त्वमिति तस्य गुणः अस्ति, अतः दृश्यते। किन्तु द्वाभ्याम् आरम्भः इति यदि स्वीकुर्मः तर्हि द्व्यणुकद्वयेन त्रिणुकम् उत्पद्यते इति वयं यदि स्वीकुर्मः कार्यगुणमहत्व अनुभवतिप्रसङ्गात्। कार्यं यदस्ति त्रिणुकं, तस्मिन् यः गुणः अस्ति महत्त्वं, तद् महत्त्वं न उत्पद्येत, न स्यात् तस्मिन् महत्त्वं। किमर्थं न स्यात्? द्व्यणुके महत्त्वं नास्ति। यदि द्व्यणुकद्वयमिति स्वीकुर्मः तदा त्रिणुकं ततः उत्पन्नमिति वक्तुं न शक्नुमः, यतः यद् महत्त्वमस्ति द्व्यणुके तत् त्रिणुकं प्रति न आगच्छति। अतः द्वाभ्याम् आरम्भे
कारण कार्यगुण महत्व अनुपपत्ति प्रसंगात्। कथम एवं भवन्तः वदन्ति इत्युक्ते सः तत्र वदति कार्ये हि महत्वं कारणमहत्वाद् वा कारणबहुत्वाद् वा। कार्यं यदि महत् इति अस्माभिः स्वीकरणीयं किं भवेत् तत्र कारणं महत् भवेत् अथवा कारणबहुत्वं वा स्यात्, कारणं बहु वा भवेत्। अत्र प्रथमस्य असम्भवात्। कारणमहत्वं तु अङ्गीकर्तुं न शक्यते, द्व्यणुकस्य महत्वम् अङ्गीकर्तुं न शक्यते। कारणबहुत्वं स्वीकरणीयं, चरमम् एषितव्यं, चरमं नाम अन्तिमं, कारणबहुत्वम् एषितव्यं, तदेव एष्टव्यम्। अतः कारणं बहु इति कथं वक्तुं शक्यते? एकं द्वयं बहु न भवति, त्रीणि सन्ति चेदेव वयं बहु इति वदामः। अतः त्रयः त्रीणि द्व्यणुकानि मिलित्वा एकं त्रिणुकं जायते इत्येव नैयायिकानां मतम्। न च चतुरादिकल्पनायां प्रमाणमस्ति। तर्हि चत्वारि द्व्यणुकानि इति स्वीकुर्मः इत्युक्ते न च चतुरादिकल्पनायां प्रमाणमस्ति, तादृशं प्रमाणं किमपि नास्ति। त्रिभिरेव महत्वारम्भ उपपत्तेः। त्रीणि द्व्यणुकानि इति स्वीकरणादेव महत्वं तत्र उत्पद्यते। अतः चतुरादिकल्पनायां प्रमाणं किमपि नास्ति। अतः परमाणुः, अतः त्रिणुकस्य महत्वम् अवश्यमस्ति। अतः एव त्रिणुकम् अस्माभिः दृश्यते इति नैयायिकानां मतम्। इति एतावत्पर्यन्तं पृथिवी आप तेजः इति निरूप्य मध्ये परमाणुनिरूपणं कृतं। तदनन्तरम् आकाशनिरूपणं करोति। शब्दगुणकम् आकाशम्। शब्दसङ्ख्यापरिमाणपृथक्त्वसंयोगविभागवत्। एकं विभु नित्यं शब्दलिङ्गकं च। शब्दलिङ्गकत्वम् अस्य कथम्? परिशेषात्। तथा हि शब्दस्तावत् विशेषगुणः सामान्यवत्वे सति अस्मदादि बाह्यैक इन्द्रियग्राह्यत्वात् रूपादिवत्। गुणश्च गुण्याश्रित एव, न च अस्य पृथिव्यादिचतुष्टयम् आत्मा वा गुणी भवितुमर्हति। श्रोत्रग्राह्यत्वात् शब्दस्य। तत्र मुद्रणदोषः अस्ति। ये पृथिव्यादीनां गुणाः न ते श्रोत्रेन्द्रियेण गृह्यन्ते यथा रूपादयः। शब्दस्तु श्रोत्रेण गृह्यते, नापि दिक्कालमनसां गुणः विशेषगुणत्वात्। अत एव अष्टभ्यः अतिरिक्तः शब्दस्य गुणी एषितव्यः, स एव आकाश इति। स च एकः, भेदे प्रमाणाभावात् एकत्वेनैव उपपत्तेः। एकत्वात् आकाशत्वं नाम सामान्यम् आकाशे न विद्यते, सामान्यस्य अनेकवृत्तित्वात्। विभु च आकाशं परममहत्परिमाणवदित्यर्थः, सर्वत्र तत्कार्योपलब्धेः, अत एव विभुत्वात् नित्यमिति इति आकाशनिरूपणं करोति। शब्दगुणकम् आकाशम्। शब्दस्य यः गुणः अस्ति तस्य आधारभूतं द्रव्यम् आकाशम्। के गुणाः सन्ति तस्मिन् आकाशे इत्युक्ते शब्दः, संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः। एतावन्तः गुणाः आकाशे सन्ति। स च आकाशः एकः, विभुः, सर्वत्र व्याप्तः, नित्यः, शब्दलिङ्गकः। लिङ्गम् इत्यस्य हेतुः इत्यर्थः, शब्दकारणीभूतः। शब्दलिङ्गकत्वम् अस्य कथम्? भवन्तः सामान्यतः विज्ञानदृष्ट्यापि द्रष्टुमर्हन्ति। यत्र व्याक्यूम् इति वदन्ति आङ्ग्लभाषायां, तादृश निर्वातस्थितौ शब्दः अस्माभिः न श्रूयते। अतः न्यायमतं तत्रापि अस्माभिः द्रष्टुं शक्यते। शब्दगुणकम् आकाशमिति ते अङ्गीकुर्वन्ति। यदि तत्र आकाश एव नास्ति, तादृशसंयोगः यदा न भवति, तादृशस्थले शब्दस्य उत्पत्तिः अपि अस्माकं न भवति। अतः शब्दलिङ्गकत्वम् अस्य कथम् इति सः पृच्छति। परिशेषात् अनुमानं करोति। शब्दः कारणं शब्दगुणकम् आकाशम् इत्यस्य किं प्रमाणम् इति चेत् तत्र अनुमानं करोति, परिशेषानुमानं। परिशेष इत्यस्य अवशिष्टम् इत्यर्थः। कीदृशं तदनुमानं? तथा हि शब्दस्तावत् विशेषगुणः। शब्दः इति कश्चन विशेषगुणः। सामान्यवत्वे सति, सामान्यं नाम जातिः,
जातियुक्तत्वं तस्य अस्ति अस्मदादि बाह्य एक इन्द्रियग्राह्यत्वात् रूपादिवत् अस्मदादि यद् बाह्येन्द्रियमस्ति मनुष्याणां यद् बाह्येन्द्रियमस्ति बाह्यैक इन्द्रियग्राह्यत्वात् बाह्य इन्द्रियमात्रेणैव शब्दः गृह्यते रूपादिवत् रूपं यथा बाह्येन्द्रियेण गृह्यते अस्माभिः चक्षुरेन्द्रियेण तथा शब्दोऽपि अस्माभिः इन्द्रियेण गृह्यते बाह्येन्द्रियेण एव गृह्यते गुणश्च गुण्याश्रित एव अयं शब्दगुणः यः अस्ति कोऽपि गुणी स्यादेव तस्य गुणी कः पृथिव्यादिचतुष्टयम् इति स्वीकुर्मः पृथिवी आपो तेजः वायुः इति स्वीकुर्मः तत् न सम्भवति किमर्थं न सम्भवति श्रोत्रग्राह्यत्वात् शब्दस्य शब्दः श्रोत्रग्राह्यः अतः पृथिवी अप् तेजः वायुः तस्य आश्रयः शब्दस्य इति अङ्गीकर्तुं न शक्यते ये पृथिव्यादीनां गुणाः न ते श्रोत्रेन्द्रियेण गृह्यते पृथिव्यादीनां गुणाः ये सन्ति रूपं रसः गन्धः स्पर्शः इति ये गुणाः सन्ति ते गुणाः श्रोत्रेन्द्रियेण न गृह्यन्ते श्रोत्र इन्द्रियेण रूपं वा रसं वा गन्धं वा स्पर्शं वा वयं ज्ञातुं न शक्नुमः शब्दः कथं गृह्यते श्रोत्रेन्द्रियेण गृह्यते शब्दस्तु श्रोत्रेण गृह्यते नापि दिक्कालमनसां गुणः शब्दः तर्हि दिक्कालमनसां गुणः इति स्वीकुर्मः इत्युक्ते तदपि न भवति विशेषगुणत्वात् शब्दः इति विशेषगुणः सः दिक्कालमनसां गुणः न भवति अतः एभ्यः अष्टभ्यो अतिरिक्तः शब्दस्य गुणी एषितव्यः पृथिवी अपो तेजः वायुः कालः अधिक आत्मा मनः इत्यादि अतिरिक्तः शब्दस्य गुणी सः एव आकाशः इति स च एकः आकाशः एकः एव भेदे प्रमाणाभावात् आकाशः बहवः सन्ति इत्यत्र प्रमाणं नास्ति किमपि एकत्वेनैव पूर्ते एकः आकाशः इति अङ्गीकारेणैव सर्वं सिद्ध्यते एकत्वात् आकाशत्वं नाम सामान्यम् आकाशे न विद्यते एतेषां नैयायिकानाम् एतदपि मतमस्ति आकाशः एकः इत्यतः आकाशत्वम् इति जातिः तत्र आकाशे नास्ति इति नैयायिकाः वदन्ति अत्र पूर्वं तत्र किञ्चित् निरूपितमस्ति अग्रिमकक्षायां तदपि वयं पश्यामः तत्र पूर्वं यदि अयं विषयः उक्तः स्यात् तर्हि अवगमने क्लेशः इति न उक्तम् इदानीम् अत्र विषयः आगतः अस्ति तान् विषयान् अग्रिमकक्षायां स्वीकुर्मः एकत्वात् आकाशत्वं नाम सामान्यम् आकाशे न विद्यते आकाशः एकः अतः आकाशत्वं न जातिः इति नैयायिकानां मतं यथा एक एव अस्ति इति व्यक्तेरभेदः इति तत्र जातिबाधकं नैयायिकानां मते अस्ति तदग्रे पश्यामः अग्रिमकक्षायां तस्य कारणं वदति सामान्यस्य अनेकवृत्तित्वात् यदि जातिः इति स्वीकरणीयम् अनेकवृत्तिः भवेत् यदा बहवः घटाः यदा भवन्ति वयं घटत्वं तत्र जातिरस्ति अनुगता जातिः इति स्वीकुर्मः घटः इति बहून् घटान् यदा पश्यामः तेषु सर्वेषु घटेषु एकं घटत्वम् अस्ति घटत्वरूपं सामान्यमस्ति इति वदामः जातिरस्ति इति किन्तु आकाशः एकः एव चेत् एकस्यैव आकाशस्य कथं तत्र जातिः वक्तुं शक्यते बहु खलु भवेत् अतः आकाशत्वं नाम जातिः सामान्यम् आकाशे न विद्यते सामान्यस्य अनेकवृत्तित्वात् जातिः चेत् सर्वेषु भवेत् एकश्चेत् तत्र जातिः अङ्गीकर्तुं न शक्यते विभुज आकाशं विभु सर्वत्र व्याप्तम् अस्ति परममहत्परिमाणवत् आकाशस्य परिमाणं किं परममहत्परिमाणम् इतोपि महत्परिमाणं तदपि किं परममहत्परिमाणं सर्वत्र कार्योपलब्धे आकाशः सर्वत्र अस्ति तत् वयं जानीमः एव अत एव विभुत्वात् नित्यमिति अत एव विभुः आकाशः सर्वव्याप्तः इत्यतः एव विभुः सर्वत्र उपलभ्यते विभुत्वात् नित्यमिति नित्यः आकाशः तस्य नाशः नास्ति इत्येवम् आकाशनिरूपणम् एतावत्पर्यन्तं कृतम् तदनन्तरं कालनिरूपणं क्रियते समयः अतीतः इत्यतः अत्र कक्ष्याम् उपसंहरामः मङ्गलश्लोकेन बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा सर्वेभ्यः धन्यवादाः शुभदिनम्।